कुक्षौ तो सागराः सर्वे सप्तदीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशं तो समाश्रिताः दुर्तक्षयकारकाः ॐ मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्गिमिमं तनोत्वरिष्टं यज्ञपुंसमिमं दधातु देवास इहमादयन्ताम् ॐ प्रतिष्ठ पादयोः पाद्यं हस्तयोः अर्घ्यं मुखे आत्मनीयं सर्वांगे स्नानीयं जलं समर्पयामि आधारशक्त्यै पृथिव्यै नमः दीपस्थदेवताभ्यो नमः गणेशाम्बिकाभ्यां नमः अपां पतये बं वरुणाय नमः वस्त्रम् उपवस्त्रं हर्यामा सुजातो ज्योतिखासः सर्मवरुधमा सारस्वान् वासु अगने स्वरूपगुं संवयस्य विभावसु वस्त्रम् उपवस्त्रं समर्पयामि यस्पविताम् वस्त्रान्तं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शोभ्रं यज्ञोपवीतं बलमस्तु तेजः समर्पयामि यज्ञोपवीतान्ते दुराचमनीयं जलं समर्पयामि गन्धानुलेपनम् ॐ त्वां गन्धर्वाय खनस्त्वामिन्द्रस्त्वां बृहस्पतेः त्वामोखदे सोमो राजा यक्ष्मादमुच्यत गन्धानुलेपनं समर्पयामि अक्षतम् ॐ अक्षन्नमे मदन्त ह्यवप्रिया अधूखत अस्तोषत शोभानभो विप्रानभिष्टया यान् विन्द्रते हरि अक्षतान् समर्पयामि पुष्पम् ॐ ओखधेः प्रथिमोदध्वं पुष्पवतेः प्रसोवरेः अश्वा इव सजित्वरेर्बेरुधः पारैष्णवः ॐ काण्डात् काण्डात् प्ररोहन्ति परुखः परुषस्परि वानो दुर्वे प्रतनु सहस्रेण सतेन च शमीपत्रम् ॐ अमङ्गलानां च शमनीं सर्वसिद्धिकरीं शुभां दुःस्वप्ननाशिनीं धन्यामर्पयेऽहं शमीं शुभां येति बाहुञ्जाया हेतिं परिबाधमानः हस्तघ्नो विश्वावयोनानि विद्वान् पुमान् पुमाग्वं सम्पतो विश्वतः नानापरिमलद्रव्याणि समर्पयामि ॐ सिन्धूरिव प्राध्वनेषु घनासो वातप्रमेयः पतयन्ति हवाघृतस्य धारा अरुखो न बाजी काष्ठा भिन्नन्नोर्मभिः पिन्वमानः मृदमदोयमयं पटवाशकः शोराभिगन्धमिदं च चतुस्समम् सपदि सर्वमिदं प्रतिगृह्यताम् धूर्वतं योऽस्मान् धूर्वतितं धूर्वयं वयं धूर्वामः देवानामसितं तमग्गुं सस्मितमं प्रपितमं देवहूतमं माम् मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद् वायुस्य प्राणस्य मुखादग्निरजायत
प्रत्यक्षदीपं दर्शयामि दीपान्ते हस्तौ प्रक्षाल्य नैवेद्यं पुरतः संस्थाप्य ॐ नाभ्याय आशीदन्तरिक्षद्वं शेष्णोर्द्योः श्यामावर्तता पद्भ्यां भूमिर्दिशा श्रोता तथा लोकान् न कल्पयन्नाम् नैवेद्यं निवेदयामि नैवेद्यान्ते आचमनीयं जलं समर्पयामि ऋतुफलं समर्पयामि ॐ इदं फलं मया देवा स्थापितं पुरतस्तव तेन मे सफलावाप्तिर्भवेज्जन्मनि जन्मनि ऋतुफलं समर्पयामि सफलताम्बूलं समर्पयामि ॐ यत्पुरुषेण हविखा देवा यज्ञमतन्वता वसन्तो शासेदाज्यं शरद्धभिः सफलताम्बूलं समर्पयामि दक्षिणाद्रव्यम् ॐ हिरण्यगर्भः श्यामावर्तताग्रे भूतस्य जातः क आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविखा विधेम मां दक्षिणाद्रव्यं समर्पयामि प्रदक्षिणाम् ॐ ये तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिणः ते काग्वं वधन्वानि तन्मसे विशेषार्घ्यम् ॐ रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानां भयङ्करता त्राता भव भवार्णवात् द्वैमातुरकृपा सिन्धो खाण्मातुरग्रज प्रभो वरदस्त्वं वरं देहे वाञ्छितं वाञ्छितार्थद अनेन सफल अर्घेण सफलोस्तु फलदोस्तु वरदोस्तु सदा मम अक्षतपुष्पाणि गृहीत्वा प्रार्थयेत ॐ आधारभूता जगतस्त्वमेका महेश्वरूपेण यथा स्थितासि अपां स्वरूपा स्थितया त्वयैतत् दाप्यायते क्लेशमलङ्गवीर्ये ज्वालाकरालमत्युग्रमशेषासुरशोदनं त्रिशूलं पातु नो भेतिर्भद्रकाली नमोऽस्तु ते विघ्नेश्वराय वरदाय सुराप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियाज्ञविभूषिताय गौरीसुताय गणनाथ नमो मुखे ते ताम्बूलं नयनयुगले काजलकला ललाटे काश्मीरं विलसति गले मौक्तिकलता स्फुरताञ्चे साटे पृथुकटितटे हाटकमयी भजामि त्वां गौरे नागपति किशोरे मविरतम् नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपासहस्ताय झषासनाय जलाधिनाथाय नमो नमस्ते प्रार्थना पूर्वकं नमस्कारान् समर्पयामि सत्सत्कोटिकोटि प्रणमामि नमामि।